श्री गणेशाय नमः। जो व्यक्ति दरिद्रता, कर्ज आदि से परेशान है या जिनकी धन उपार्जन नहीं होता, जिनको धन की चाह है, उनके लिए श्री गणपति का यह धनदा गणपति स्तोत्रम अत्यंत लाभकारी है। एक हरे कुंडे में मूंग रखें और गणेश पूजा करके इस स्तोत्र का पाठ करें और अपने व्यवसाय कार्यस्थल पर जाते हुए कुछ मूंग निकालकर साथ ले जाएं। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभिनम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ घां घां घ्रीं घ्रूं घ्रैं घ्रौं घ्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव, चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः, तस्य गेहं च देहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभिनम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ घां घां घ्रीं घ्रूं घ्रैं घ्रौं घ्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव, चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः, तस्य गेहं च देहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभिनम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ घां घां घ्रीं घ्रूं घ्रैं घ्रौं घ्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव, चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः, तस्य गेहं च देहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभिनम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ घां घां घ्रीं घ्रूं घ्रैं घ्रौं घ्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव, चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः, तस्य गेहं च देहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभिनम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ घां घां घ्रीं घ्रूं घ्रैं घ्रौं घ्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव, चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः, तस्य गेहं च देहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभिनम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य गेहं च देहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभिनम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य गेहं च देहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभिनम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य गेहं च देहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभिनम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य गेहं च देहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभिनम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य गेहं च देहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभिनम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य गेहं च देहं च स्वयं लक्ष्मीर्न मुञ्चति।